All right, we are live on YouTube. Okay. Thank you, Prabhu. Is the channel name Tutori? Yes. Thank you, Prabhu. Okay. Welcome. Um, okay, Hare Krishna, everybody. Thank you so much for joining the Gita Recitation program on behalf of ISKCON Chicago. We welcome you all. His Grace Madhumanga Prabhu is going to give a short introduction to the program, and then we will begin with the recitation. Thank you, Madhumanga Prabhu. Thank you, Vrajpati Prabhu. I'm trying to admit the audience as we, I think, commence this recitation yajna. And also, I'm actually waiting for Balram Prabhu. He said that he will join us. I've asked him to Okay, sounds good. speak. So, yeah, let's see. Sure. Let's Sure. give 1 or 2 minutes. Hopefully, he can join soon. We don't have to wait too long. Yeah, I wish this Zoom thing does it automatically. I'm trying to look at it so that I can admit devotees as they join. Yeah, I can try to handle the admission. Okay. So meanwhile, if you want to check with Balaram Prabhu, Yeah, let me send a quick message to him. by calling him. Yeah. Okay. Hare Krishna, everyone. Balram Prabhu, you're here? Hare Krishna, Balram Prabhu. Hare Krishna, am I audible? Wonderful. Thank you. Nice to see you. Hare Krishna. Hare Hare Krishna. Krishna. Hare Krishna, Prabhuji, Hare Krishna. So I would like to request Balram Prabhu to kick us off with this Gita Yajna. Balram Prabhu, it's all yours. Hare Krishna. Om Jnanatimirandasya Jnananjana Shalakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namaha. Namo Vishnupadaya Krishna Prishtaya Bhutale Srimate Bhaktivedanta Swami Niti Namane. Namaste Saraswati Deve Gauravani Pacharane Nirvishesha Shunyavadi Paschatya Deshatarine. Hare Krishna. So I won't take much time.
since the focus is more on the recitation of this Gita verses, 700 verses for the next few hours. I just want to add a couple of things. The emphasis on Gita, this is something that our founder Acharya Srila Prabhupada time and again emphasized it throughout his teachings, through his books, whether it is Srimad Bhagavatam, Chaitanya Charitamrita, or any other literature, we will see references to the core teachings of Bhagavad Gita. And that's like the foundation for all of us who are serving, practicing devotional service within the International Society for Krishna Consciousness. Bhagavad Gita is the foundation. Although sometimes we think or we say Bhagavad Gita is like the introduction or the ABCD, but this ABCD is very, very important, because if you don't understand the ABCD, you cannot go on to study higher subjects. So, and it may take not only just few years, but it may take lifetimes to understand the essence or the core teachings of Bhagavad Gita. That's why Srila Prabhupada, our founder Acharya, time and again emphasized bringing Bhagavad Gita in every verse, in every purport that he wrote, Srimad Bhagavatam, Chaitanya Charitamrita. He will bring out the core teachings of Bhagavad Gita. Now, most of us, we are focused on the essence, but at the same time, while we are focused on the essence, the core teachings, right? Because there is Krishna, and then there is Krishna's system. They are inseparable, right? Krishna's system is something what Krishna talks about in Bhagavad Gita, how to live and act in this world that will not only help us deal with the dualities that exist in this material world. While we are dealing with the dualities of the material world, it also allows us or gives us a understanding of how to love and serve the person who's behind this creation, that is Shri Krishna. So the essence can be approached from many ways and many different angles, right? So for you and me, those of us who are working and living and breathing in this world, the essence is action, right? The action that is dedicated to the Supreme Lord Bhagavan Sri Krishna. So whatever activities that we do, right? Krishna says in the 9th chapter, 27th verse, Yat karoshya dashnashi yat johoshi dadashiyat yat tapasyasya kaunteya tat kuroshva mada arpanam. This word mada arpanam is very, very important. What Krishna is emphasizing is that, you know, whatever you do, whatever you eat, whatever tapasya you perform, whatever hearing that you do, right? It is all need to be mad arpanam. It has to be offered to Krishna, right? So this is very, very applicable to all of us. Right? We live and breathe in this world. We perform so many actions, so many activities. Those actions, activities has to be dedicated, or it has to be offered to Krishna, so we can become free from the reaction of that activity, right? And while we continuously keep this particular principle in the foreground, what happens? We naturally or very easily are able to develop that strong attachment and strong devotion towards Bhagavan Sri Krishna, right? So Bhagavad Gita, it's not just an ABCD, but this is like the foundation. If you study and if you understand Bhagavad Gita's teachings properly, we are able to live in a way where, although the dualities exist, we are able to very wonderfully transcend those dualities, right? One of the very essential verse that Krishna spoke, which was way in the beginning of Bhagavad Gita, right? Second chapter, 14th verse. Krishna says, Matra sparshas tu kaunteya, shita ushna sukha dukkhada, agama apayino anityas, tam titikshasva bharata. Tam titikshasva bharata. That you have to learn to tolerate the dualities of this material world. But you cannot just, if you keep reciting this verse, tolerance will not just suddenly come and reside in your heart, right? So while we are working, we have to gain the understanding that there is going to be heat and cold, there is going to be happiness and distress.
right? Toleration basically means the understanding that this will come, misery will come, happiness will come. Don't become disturbed by that. Just offer it all to Krishna and then carry out our life, right? So I was told I'm supposed to speak only for a few minutes. So the teachings of Bhagavad Gita are so fascinating, especially the um, the, uh, the various commentaries that exist or that are there, within our Vaishnava tradition, devotees speaking from different angles, the teachings. It is quite fascinating. It only just makes us love this personality, Sri Krishna, more and more. If we are carefully studying this, not just focused on the essence, but also understanding some of the details, how those details lead to the essence. That is also important for as devotees for us to understand. So we will begin, I believe. Madhumangal Prabhu, thank you very much for organizing and setting this up. We have next few hours where we will focus on recitation. Now, one quick housekeeping item. I think most of us can recite the verses, but just make sure that we keep a good pace, so that we can finish on time. So, especially some of us who have kids reciting, just make sure the parents are behind and we keep that pace and keep it moving from one chapter to other chapter. And if you run into any issues, we are here. We'll be here online to help. But otherwise, let's recite this with love and devotion, and as a genuinely from our core of our heart, thanking Srila Prabhupada for giving us Bhagavad Gita as it is. Thank you very much. Hare Krishna. Thank you so much, Balram Prabhu. Thank you very much for your kind inspiration as we embark on this yajna. So with our inspiration, I just wanted to quickly take maybe a few seconds to show this flyer or the picture that we have put together for ISKCON Chicago's Live to Give campaign. Today is, of course, Gita Jayanti Day that we are locally celebrating here in Chicago. At the same time, worldwide, today is also celebrated as World Gita Day because they want to promote and you know inspire others who have not heard of Bhagavad Gita, and we will be surprised at how many others have not yet come across this timeless wisdom. So our goal is to give this to as many people as possible for this month. This is the month of giving, uh, giving gifts, taking gifts, and this is a timeless gift that we can give to others. So we're encouraging those of us who are able to give this gift to others, please do so. If you think that, oh, I cannot give it to others, but I still want to take part in this initiative, then please do let us know. We can give it on your behalf. All you have to do is contact me or someone at the temple, and we can help you with the distribution of these Bhagavad Gitas on your behalf so that you get the Sukriti. At the same time, those who are receiving this gift of Bhagavad Gita, they get the eternal benefit also. So please do consider. Without further ado, we will start with our introduction. On the introduction of the Bhagavad Gita, there are the Mangalacharna prayers. We will chant those together. And then our first chapter will be recited by Namish Prabhu, who is eagerly waiting since the beginning. So let us get started. Om Jnana Timirandasya Jnananjana Shalakaya Chakshuranmilitam Yena Tasmai Shri Gurave Namaha Shri Chaitanya Manobhishtam Sthapitam Yena Bhutale Swayam Rupa Kadamahyam Dadati Swapadantikam Vandeham Shri Guru Shri Yuta Padakamalam Shri Gurun Vaishnavamscha Shri Rupam Sagrajatam Sahagana Raghuna Dhanvitam Tam Sajivam Sadvaitam Savadhutam Parijana Sahitam Krishna Chaitanya Devam
Sri Radha Krishna Padan Sahagana Lalita Shri Vishakhanvitamscha. He Krishna Karuna Sindho Dinabandho Jagatpate Gopesha Gopika Kanta Radha Kanta Namostute Tapta Kanchana Gaurangi Radhe Vrindavaneshwari Vrishabhanu Sute Devi Pranamami Hari Priye Vancha Kalpatarubhyascha Kripa Sindhubhya Evacha Patitanam Pavanebhyo Vaishnavebhyo Namo Namaha जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. So on the screen, for those of you who are interested, I will be scrolling for each chapter, that Sanskrit verses, and hopefully everybody can try to be at the same pace as the reciter, and then we will all continue to uh, read or chant, I should say. And for the first chapter, I have Namish Prabhu. So Namish Prabhu, you can unmute yourself and start reciting, and I will keep moving the verses. And those of you who are all on the call, please feel free to chant along. If you are not going to have any background noises, then you can unmute so that everybody can hear you chanting. But if you think that there may be some background, noises, etc., then please do mute yourself so that others don't have to be inconvenienced. Okay, thank you. Prabhu, it's probably best to keep everyone muted. Okay. Just because of the sync issues with Zoom. Okay, that's fine. Then yeah, the request from Rajpati Prabhu is that except for the main reciter that's leading the recitation, please mute yourselves. I will also mute myself, and then those of you who are unmuted, please do follow along. Mangal Babu, you have Yes. your screen on, right? I mean, maybe you can just change the advanced mode, and that way, otherwise you'll have to keep scrolling because you can only keep the verses. Which mode, Prabhu? Sorry. If you go up, click on that, show advanced view, go on the top. If you go, and then just remove everything else, just keep the verse. Remove the Devanagari. Check it, you can check it, yeah, check. Remove the purport. Yeah, there you go. You can zoom it that Wow, way. I didn't know this. Thank you. I learned something today. Thank you. This is it, right, Prabhu? Yeah, this is it. Yeah, that way we got focus more on the Perfect. Okay. This is awesome. Wonderful. Prabhuji, one request, can we zoom a little bit more? Yeah, I can try Thank you. that. 1 second. So, That's good, Prabhu. Thank you. okay, great. Thank you. All right, I'm going to mute myself. And if you have any questions, post them on the Zoom chat window. Otherwise, happy recitation. Hare Krishna. ॐ श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। अथ प्रथमोऽध्यायः अर्जुनविषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढम् दुर्योधनस्ततः आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्येताम् पाण्डुपुत्राणाम् आचार्य महतीं चमूं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथाः
दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्ति भोजश्च सव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तमा नायका मम सैन्यस्य सन्न्यर्थं तां ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च भवनः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां फलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेव विरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जयनं हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योचैः शङ्खं दद्मो प्रतापवान् ततः शङ्काश्च भीर्यश्च वनवानकगोमुखाः सहसैवाभ्यहन्यन्त शशब्दस्तु मलोभवत ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवाश्चैव दिव्यौ शङ्खौ प्रदमतुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जय पौन्द्रं धर्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ कास्यश्च परमेश्वासः शिखण्डी च महारथाः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वेषां पृथिवीपटे सौभद्रश्च महाबाहुः शङ्खं दद्मौ पृथक् पृथक् सघोषधार्तराष्ट्राणां हृदयानि व्यदारयत नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् अत व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमहमिहि अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धिर्प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणा प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतां समवेतान् कुरु इति तत्र पश्येत् स्थितान् पार्थ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परया विष्टं विषीदन्नद इदं ब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्णं युत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संशते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयानुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राजेन गोविन्द
किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नः राज्यं भोगसुखानि च त इमेव स्थिता युद्धे प्राणस्त्यक्त्वा धनानि च आचार्यः पितरः पुत्राः तथैव च पितामहान् मातुलान् श्वशुरः पौत्राः श्यालाः सम्बन्धिनस्ततः एतान् हन्तुमिच्छा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतोः खिन्न मही कृते निहत्य धार्तराष्ट्राणः का प्रीतिः स्यात् जनार्दन पापमेवं निषेधस्य अस्मान् हत्वैतान् तथायनः तस्मान् न वयं हन्तुं दातराष्ट्रान् स बान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यपि न पश्यन्ति लोभोपहति चेतसः कुलक्षये कृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयम् अस्माभिः पापादस् अस्मान् निवर्तितम् कुलक्षये कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनः धर्मे नष्टि कुलं कृष्ण अधर्मोऽभिभवत्युत अधर्मभिभवत् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टा सुवार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदक्रियाः दोषैरेतैः कुलज्ञानं वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्मः कुलधर्मश्च शाश्वतः उत्साहः कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राजसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मम प्रतिकारम् अशस्त्रशस्त्रपाणयः धार्तराष्ट्ररणे हन्युः तन्मे क्षेमचरं भवेत् सञ्जय उवाच एवमुक्तो अर्जुनः शङ्के रथोपष्टदुपशाविशत् विसिज्यामि सचरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुन विषादयोगो नाम प्रथमोऽध्यायः। Thank you. Balaram Prabhu, would you like to lead chapter 2, please? I'm little getting distracted with the changing the slides and admitting the audience. Sure, no problem. I'll do that. Thank you. Please, you, I'll do it. Thank you. Sanjay Vacha Tam Tatha Kripayavishtam Ashrupurnakulekshanam Vishidantamidam Vakyam Uvacha Madhusudana Shri Bhagavan Uvacha Kutastva Kashmalamidam Vishame Samupashtitam Anaryajustam Asvargyam Akirti Karam Arjuna Klaibyam Asmagama Partha Naitattavi Upapadyate Shudram Hridaya Daurbalyam Tvakto Tishta Parantapa Arjuna Uvacha Katam Bhishmam Aham Sanke Dronam Cha Madhusudana Ishubi Pratiyotsyami Pujarava Arisudana Gurun Hatva Hi Mahanubhavam Shreyo Bhoktum Bhakshamapi Haloke Hatvarta Kamastu Guruniva Bunji Yavogan Rudira Pradiktan Nachaitad Vidma Kataram Nagariyo Yadva Jayame Yadi Vano Jayayu Yaneva Hatvana Jijivishwams Te Avaste Pramukhe Dhartarashtra Karpanya Dosho Pahata Swabhava Rachami Tvam Dharma Samurda Chetaha
यक्षेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यास्तेऽहं साधिमां त्वं प्रपन्नम् न हि प्रपश्यामि ममाप्नुयात् यक्षोकम् उच्चशोनम् इन्द्रियाणम् अवाप्य भूमौ असपत्नं वृद्धं राज्यं सुरानमपि चाधिपद्यम् सञ्जय उवाच एवम् उक्त्वा ऋषिकेशं गुडाकेश परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तामुवाच ऋषिकेश प्रहसन्नैव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच असोच्यमन्वसोचस्त्वां प्रज्ञावादंश्च भाषसे गतासुमगतासुंश्च नानुशोचन्ति पण्डितः न त्वेवाहं जातु नाशं न त्वं नेमे जनाधिप न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मूयति मात्रस्पर्शस्तु कौन्तेय शीतोष्णसुखदुःखदा आगमपायिनो नित्यस्तां तितिक्षस्व भारत यं हि न व्यतन्त एते पुरुषं पुरुषर्षभः समदुःखसुखं धीरं सोऽमृत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वन्यस्तत्र तत्त्वदर्शिभिः अविनाशी तु तद्विधि येन सर्वमिदं ततं विनाशम् अव्ययस्यस्य न कश्चित् कर्तुम् अर्हति अन्तवत् इमे देहे नित्यशोक्तशरीरिणः अनाशिनो अप्रमेयस्य तस्माद्युद्धस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभयोतो न विजानीतो नायं हन्ति न हन्यते न जायते मृहते वा कदाचिन्नायं भूत्वा भावितवान् भूय अजो नित्यशाश्वतो अहं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनम् अजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकां वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्ति आपो न शोचन्ति मारुतः अचद्य अहम् अद्वयो अहम् अक्लेद्यो अशोच एव च नित्यसर्वगतस्थाणुरचलो अयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽहम् अविकारोऽयम् उच्यते तस्माद् एव विदित्वैनं नानुशोचितुम् अर्हसि अतच्चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुम् अर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादप्यर्हते न त्वं शोचितुम् अर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधानानि एव तत्र का परिवेदना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यम् आश्चर्यवच्चैनमन्यशृणोति तथैव कश्चित् देहि नित्यम् अवेद्यो अहं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुम् अर्हसि स्वधर्ममपि चावेक्ष्यं न विकम्पितुम् अर्हसि धर्मयाद्धि युद्धात् श्रेयोऽन्यात् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनं क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अतश्चेत्त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययम् सम्भाविस्तचाकीर्तिर्मरणादतिचीर्यते भयाद्रणद् उपहर्तं मंशयन्ते त्वमहारथः येषां च त्वं बहुमतो भूत्वा यस्यासि लाघवम् अवच्यवादंश्च बहून् विदिष्यन्ति तथा तवाहिता निन्दस्तव समार्त्यं ततो दुःखं तरुन्न किं हतो वा प्राप्यसि स्वर्गं हित्वा वा भोगस्य महिं तस्माद् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः
सुखे दुःखे समे कृत्वा लाभालाभौ जयाजयो तथो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि एष ते अभिहितः सांख्ये बुद्धिर्योगे त्वइमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहा विक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेहा कुरु नन्दन बहुशाखा हि अनन्तश्च बुद्ध्यो अव्यवसायिनम् यामिमां पुष्पितां वाचं प्रवद्यन्ति अविपश्चित वेदवादरता पार्थ नान्यदस्तीति वादिना कामात्मनः स्वर्गपरा जन्म कर्म फल प्रदान क्रिया विशेष बहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्य प्रसक्तानां तयापहर्त चेतसां व्यवसायात्मिका बुद्धि समादौ न विद्यते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावान् अर्थ उदपाने सर्वथा सम्प्लतोदके तावान् सर्वेषु वेदेषु ब्रह्मण्यस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्त्व कर्मणि योगस्त्व कुरु कर्माणि सङ्गं त्वक्ता धनञ्जय सिद्ध्य सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण हि अवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणम् अन्विच्छ कृपणा फलहेतवा बुद्धियुक्तो जहातीत उभये सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योगकर्मसु कौशलम् कर्मजां बुद्धियुक्ता हि फलं त्वक्ता मनीषिण जन्मबन्धविनिर्मुक्ता पदं गच्छन्ति अनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितिरश्यति तदा गन्तस्य निर्वेदं श्रोतव्यश्चाश्रुतस्य च विप्रतिपन्नत्ते यदा स्थायति निश्चल समाधौ अचला बुद्धिस्तदा योगम् अवाप्स्यसि अर्जुन उवाच प्रजाहति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्ये एवात्मनः तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेषु श्री भगवान वाच प्रजाति यदा कामान् सर्वन् पार्थमनोगतान् आत्मनेव तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेषु अनुद्विग्नमनः सुखेषु विगतस्पर वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्र निहेसस्तत्तत् प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा सम्मार्ते चाहं कुर्मो अङ्गानि सर्वशः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनां रसोवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो यपि कौन्तेय पुरुषस्य विपश्चिता इन्द्रियाणि प्रमार्थीनि हरन्ति प्रशभं मना तानि सर्वाणि संयम्य युक्त आसित मत्परः वशे हि यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठतः ध्यायतो विषयान् पुंसा सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामा कामत् क्रोधो अभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेष विमुक्तस्तु विषयान् इन्द्रियश्चरान् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो हि आशो बुद्धिर्पर्यावितिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयन्त शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतान् यान्मनो अनुविद्यते तदस्य हरति प्रज्ञान वायुर्नावम् इवाम्बसि तस्माद् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता यानि च सर्वभूतानां तस्य जागृति संयमी यस्मात् जागृति भूतानि सा निशा पश्यतो मुने अपूर्यमानम् अचलप्रतिष्ठं समुद्र आप प्रविशन्ति यद्वत्
तद्वत् कामयं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् पुमाश्चरति निष्प्रह निर्ममो निरङ्कार स शान्तिमधिगच्छति एष ब्रह्मे स्थितं पार्थ नैनं प्राप्य विमूयति सितस्वस्य अन्तकाले अपि ब्रह्म निर्वाणं रक्षति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। Thank you, Prabhu. Next, Jagannath Chandra Prabhu, chapter 3. Thank you, Prabhu. Hare Krishna. Arjuna uvacha jyayasi chet karmanasте mata buddhir janardana tattim karmani ghore mam niyojayasi keshava vyamisrevena vakyena buddhim mohayasi vame tadekam vada nischitya yena shreyoham apnuyam. Shri Bhagwan uvacha लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणमनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समाधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते हि वश कर्म सर्वप्रकृतिर्जैगुणे कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रियैर्कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म ज्यायो हि अकर्मणः शरीरयत्रापि च तेन प्रसिद्धेत अकर्मणः यज्ञात् कर्मणः अन्यत्र लोकोऽयं कर्मबन्धनः तदर्थ कर्म कौन्तेय मुक्तसङ्गः समाचर स यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेन प्रसविष्यद्वेन येन वोऽस्तिष्ठ कामतो देवान् भावतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयःपरमवाप्स्यथ इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभावितः तैर्दन्तान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव स यज्ञशिष्टासिनः सन्तो मुच्यन्ते सर्वकिल्बिषै भुञ्जते ते त्वगं पापा ये पचन्यात्मकारणात् अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भव यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भव कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति विहय अघायुन्द्रिया रामो मोघं पार्थ स जीवति यस्व आत्मतुरेव स्यात् आत्मतृप्तश्च मानव आत्मनेव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनाथो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थीवपाश्रय तस्मादसक्तः सततं कार्यकर्म समाचर असक्तो हि आचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् अस्थिता जनकादय लोकसङ्ग्रहं हि संस्पर्शं कर्तुमर्हसि यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तम् अवाप्तव्यं वर्त एव च कर्मणि यदि ह्यं न वर्तेयं जातु कर्मण्यतन्द्रित मम वर्त्मानुवर्तन्ते मनुष्य पार्थ सर्वश
उत्सिदेयुरिमे लोका न कुर्या कर्म चेदहम् शङ्करस्य च कर्ता स्याम् उपहन्यामि मा प्रजा सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्ता चिकीर्लोकेषु सङ्ग्रहम् न बुद्धिभेदं जनयेत् अज्ञानं कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणे कर्माणि सर्वशः अहंकार विमुक्तात्मा कर्ताहम् इति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयो गुणागुणेषु वर्तन्त इति मत्वा न सञ्जते प्रकृतेर्गुणसम्मूढा सञ्जते गुणकर्मसु तान् कृत्सन्विदो मन्दा कृत्सन्विन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यास्यादात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानव श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये ते त्वदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढास्तान् विद्धि नष्टान् चेतस सदृशं चेष्टसे स्वस्य प्रकृते ज्ञानवानपि प्रकृतिर्यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितो तयो न वशमगच्छेतो हि यस्य परिपन्थिनो श्रेयान् स्वधर्मो विगुण परधर्मास्वनुष्ठितात् स्वधर्मे निधनं श्रेय परधर्मो भयावह अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुष अनिच्छानभिभाषणेन बलादिव नियोजित श्रीभगवान् उवाच काम एष क्रोध एष रजोगुणसमुद्भव महाशनो महापाप्मा विद्ययेन निर्वैर्णाम् धूमेन म्रियते वह्निर्यथादर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा देनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणेन च इन्द्रियाणि मनोबुद्धिर्स्याधिष्ठानम् उच्यते एतद्विमोहयस्येष ज्ञानमावृत्य देहिनम् तस्मादिन्द्रियाण्याद्यो नियम्य भरतर्षभ पाप्मनं प्रजहीयेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धो यो बुद्धि परतस्तु स एवं बुद्धि परं बुद्ध्वा संस्तभ्यात्मान आत्मना च हि शत्रुं महाबाहो कामरूपं दुरासदम्. Thus ends the Bhakti Vedanta purport of the third chapter of Srimad Bhagavad Gita in the matter of Karma Yoga or the discharge of one's prescribed duty in Krishna consciousness. Thank you, Prabhu and Mataji. Now, chapter 4, Kaushalya Mataji. Yeah, Hare Krishna. Hare Krishna. अध्याय चौथो ट्रान्सेंडेंटल नॉलेज. श्री भगवान उवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मान्मने प्राह मनोरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तमिमं राजर्षयो विदुः सकाले नेह महता योगो नष्ट परं तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यमृतदुत्तमम्. अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति. श्रीभगवान् उवाच बहूनि मे व्यतीतानि जन्मनि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थं परन्तप
अजोऽपि सन् व्यत्मात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं Mataji, I am unable. तदात्मानं Okay. सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्ता देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पुता मद्भावमागताः ये यथा मां प्रपद्यन्ते तां तथैस्वं भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षतः कर्मणा सिद्धिं यजन्त इह देवता क्षिप्रं हि मानुषे लोके सिद्धि भवति कर्मजा चातुर्म्यवण्य मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां कर्माणि लिप्यन्ति न मे कर्म फले स्पृहा इति मायोऽभिजानाति कर्मभिः स Hare Krishna Mataji, we are losing you from time to time. Are you there? Hare Krishna. Okay, we will continue. Hopefully Mataji could join soon. एवं ज्ञात्वा कृतं कर्म पूर्वाभिरमिमुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वातरं कृतं किं कर्म किमकर्मेति कवयोऽपि अत्र मोहिता तत्ते कर्मं प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो हि अपि बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मणि अकर्म यः पश्येद् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भा कामसङ्कल्पवर्जिता ज्ञानाग्निदग्धकर्माणां तमाहुः पण्डितां बुधा त्यक्त्वा कर्मफलसङ्गं नित्यतृप्तो निराश्रयः कर्मणि अभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन् नाप्नोति किल्बिषम् यादृच्छलाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्ध असिद्धौ च कृत्वापि न निबध्यते. Kaushalya Mataji joined again? Yeah, actually, sorry, internet connection problem. Should I Okay. continue? Yes, continue please. Text 23 onwards. Okay, so 22. 23. Sorry for that. Okay, 23, yes. गतसङ्गस्य मुक्तस्य ज्ञानस्य 23. Yes, Mataji, you're right. गतसङ्गस्य मुक्तस्य ज्ञान Hare Krishna Mataji, I have to apologize, but we're not able to hear you again. Maybe your internet is having some trouble. Okay, I apologize, but we will continue. गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः
यज्ञायाचारतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवं एवापरे यज्ञं योगिना पर्युपासते ब्रह्माग्नौ अपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रग्राणीन्द्रियाणि अन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्या इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम योगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपयज्ञा योगयज्ञस्तथा परे स्वाध्याय ज्ञानयज्ञश्च यतया संसिता व्रता अपाने जुह्वति प्राणं प्राणे अपानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणः अपरे नियताहार प्राणान् प्राणेषु जुह्वति सर्वे अपि एते यज्ञो विदो यज्ञक्षपितकल्मषः यज्ञासिष्टामृतो भुजो यान्ति ब्रह्म सनातनम् नायं लोकोऽस्ति अयज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञा ज्ञानयज्ञा परन्तपा सर्वं कर्मैखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ते ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यस्यसि पाण्डव येन भूतानि शेषानि द्रक्ष्यसि आत्मनो अथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानाप्लवेनैव वृजीनं सन्तरिष्यसि यथा इद्धांसि समिद्धोऽग्निर्भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रं इह विद्यते तत्स्वयं योगसंसिद्धा कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतान्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञाश्चाश्रदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसंन्यास्तकर्माणां ज्ञानसंच्छिन्न संशयान् आत्मवन्तं न कर्माणि निबध्नति धनञ्जयः तस्मादज्ञानसम्भूतं हृष्टं ज्ञानासिनात्मनः चित्वैनं संशयं योगम् आतिष्ठोतिष्ठ भारत. Chapter 5. I have Mohit and Rasa Bihari Mataji. Krishna. Hare Krishna Mataji, please go ahead. Arjuna Vacha Sanyasam Karmanam Krishna Punar Yogam Chasam Sasi Yachaya Itayorekam Tame Bruhi Sunishtitam Shri Bhagavan Vacha Sanyasa Karma Yogascha Nishaya Karav Ubhau Tayostu Karma Sanyasat Karma Yogo Vishishyate Kena sa nitya sanyasi yonat vesti nakankshati nitvanvo hi mahabaho shukam bandhat pramuchate shankya yogo pritag balha pravandanti na panditaha ekamapya stita samyag ubayor vindate phalam
Yat Shankyai Prapyate Sthanam Tad Yogerapi Gamyate Ekam Shankyam Cha Yogam Cha Ya Pashyati Sapashyati Sanyasastu Mahabaho Dukam Aptum Ayogataha Yoga Yukto Munir Brahmana Chirena Digachati Yoga Yukto Vishuddhatma Vijitatma Jitendriha Sarvabhutatma Bhutatma Kurvanapi Nalipyate Neva Kinchit Karomiti Yukto Manye Tatapati Vid Pasyan Shiman Shprisan Jigran Ashnangachan Svapam Swasan Kalapan Vishtyam Grihan Unmishan nimishan api indriyan indriyarteshu vartanta iti darayan brahmanyadaya karmani shangam tyaktva karoti ya lipyate na sa papena padmapatram ivambasha kayena manasa buddhya kevalar indriyar api yogina karma kurvanti shangam tyaktvam shudhaye Yukta karma phalam tyaktva shantimapnoti naishtikim ayukta kamakarena pale sakto nipadyate sarva karmani manasa sanyaste sukham vasi navadvare pure dehi neva kurvan na karayan na kartritvam na karmani lokasya shijati prabhu na karma phala samyogam svabhavastu pravartate nadate kshatin apam kashyatit papam nachaiva sukritam vibhu agnaneva vritam jnanam tenam muhyati jantavaha jnanane Jnanane tu tad agyanam yesham nashitam atmana tesham aditya vadgyanam prakashayati tad param tad buddhayas tad atmanas tad nishtas tad parayanaha gachantya punar avritim jnana nirduta kalmashaha vidya vinaya sampane brahmane gavihastini Shuni chaiva svapake cha pandita samadarshinaha ihaiva tair chita sargo yesham shamye stita manaha nirdosham hi samam brahma tasmat brahma nite stitaha na prahishet priyam prapya no dvijet prapya cha priyam stira buddhira samudho Brahmavid Brahmani stitaha aya sarpe shvishvasatatma vindatyatma yat sukham sa brahma yoga yuktatma shukam akshayam ashnute yehi samsparshas jaboga dukha yona ya evate adyantavanta konteya Nateshu Ramate Buddha Shaknoti Tevaya Ya Sodhum Praksharira Vimokshanahat Kamakrodo Bhavam Vegam Sayukta Sa Sukhi Naraha Yonta Shuko Natar Aramas Tatantar Jyotirevaya Sayogi Brahma Nirvanam Brahma Bhuto Digachati Lavante Brahma Nirvana Ishayakshina Kalmashaha China Dveva Yatatmana Sarva Bhuta Hiterata Kamakroda Vimuktanam Yatinam Yata Chetasam Avito Brahma Nirvanam Vartate Viditatmanam Sparshan Kritva Bahyams Chakshushtevantare Bruvho Pranapanos Samo Kritva Nashabhyantara Charino Yatendriya Manor Munir Moksha Parayana Vigate Cha Bhaya Krodo Ya Sada Mukta Eva Saha
Bhoktaram Yagatapasam Sarvaloka Maheshwaram Suridam Sarvabhutanam Yatpamam Shanti Nichati. Thank you, Mataji and Prabhu. Next, chapter 6, Rajbhumi Mataji. Shri Bhagavan Uvacha Anashrita Karma Phalam Karyam Karma Karoti Yah Sasannyasi Cha Yogi Cha Na Niragne Cha Chakriyah Yam Sannyasam Iti Prahur Yogam Tam Vidhi Pandava Naya Ashtanasya Sankalpo Yogi Bhavati Kashchana आरुरुक्षोर्मुनेर्योगं कर्म कारणम् उच्यते योगारूढस्य तस्यैव शमः कारणम् उच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्व अनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धारेद आत्मानात्मानं न आत्मानम् अवसादयेत् आत्मैव हि आत्मनो बन्धुर् आत्मैव रिपुर् आत्मनः बन्धुरात्मनः मनस्तस्य येनात्मैवात्मना जितः अनात्मानस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मन्माना महानयोः ज्ञानविज्ञान तृप्तात्मा कुतोस्थो विजितेन्द्रियः युक्तेत्य उच्यते योगी समलोष्टस्मा कंचनः शृण् मित्रारि उदासीन मध्यस्थदेवस्य बन्धुषु साधुष्व अपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जितः सततम् आत्मानं रहसि स्थितः एकाकी यत चित्तात्मा निराश्रित अपरिग्रह शुचौ देशे प्रतिष्ठाप्य स्थिरम् आसनम् आत्मनः न इति उच्चितं नाति चलि चैलाज्ञ कुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यत चित्तेन्द्रियक्रियः उपाविश्यानि युञ्ज्यात् योगम् आत्मविशुद्धये समं कायस्थिरो धारयन् अचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चान्वलोकयान् प्रशान्तात्मा विगतभिः ब्रह्मचारी विरते स्थितः मनः संयम्य मच्चित्तो युक्त आशित मत्परः युञ्जन् एवं सदात्मानं योगी नियतमानसः संजितं निर्वाण परमां मत्समस्थाम् अगिच्छति नात्यस्नातस्तु योगोऽस्ति न चैकान्तम् अनशन्तः न चाति स्वप्नशीलस्य जाग्रतो नैव च अर्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मैवाविष्ठितते निष्प्रह सर्वकामेभ्यो युक्ते उच्यते तदा
यथा दीपो निर्वातस्थो निकटे सोपमा स्मृता योगिनो यच्चित्तस्य युञ्जतो योगम् आत्मनः यतो पारमते चित्तं निरूढं योगसेवया यत्र चैवात्मनात्मनं पश्यन् आत्मनि तुष्यति सुखम् आत्यान्तिकं यत्तद् बुद्धिग्राह्यम् अतीन्द्रियं वेत्ति यत्र न चैव्यं स्थितश्चलति तत्त्वतः यं लब्ध्वा च परं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचल्यते तं विद्या दुःख संयोग वियोगं योग संहितं स निश्चयेन योक्तव्यो योगो निर्विचेतसः संकल्प प्रभवान् कामानां त्यक्त्वा सर्वान् अशेषतः मनसैवेन्द्रियग्रामं विनिमय समन्ततः शनैः उपमरेत् बुद्धया धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चित् अपि चिन्तयेत् यतो यतो निश्चलति मनश्चञ्चलम् अस्थिरं ततस्ततो नियमात् आत्मन्य एव वशं नयेत् प्रशान्तमनसं हि एनं योगिनं सुखम् उत्तमम् उपैति शान्तराजसं ब्रह्मभूतम् अकल्मषम् युञ्जन् एवं सदात्मानं योगी विगत कल्मषः सुखेन ब्रह्म समर्शनम् अत्यन्तं सुखम् अश्नुते सर्वभूतस्थम् आत्मानं सर्वभूतानि चात्मनि इक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्यां न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजते एकत्वं सर्वभूतस्थितं यो मां भजते एकात्वम् आस्थितः सर्वत्र वर्तमानोऽपि स योगी मयि वर्तते आत्मोपमयेन सर्वत्र समं पश्यति यो अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एत्याहं न पश्यामि चञ्चलत्वात् स्थिरं चञ्चलं हि मनः कृष्ण प्रमाति बलवेद्रम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवान् उवाच अस्मास्यं महाबाहो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते अस्मयात्मा योगो दुष्प्राप इति मे मनः वश्यात्मा तु यथा शक्यो वाप्तुम् उपायतः अर्जुन उवाच अयाति श्रद्धया अपेतो योगचलितो मानसः अप्राप्य योग संसिद्धिं कामगतिं कृष्ण गच्छति कच्छिन्नो भया विभ्रष्टश्च छिन्नाभरम् इव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पति एतन्मे संशयं कृष्ण चेतुम् अर्हसि अशेषतः
त्वदन्य संशयस्य चेता नहि उपपद्यते। श्री भगवान उवाच पार्थानेव नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वत समाः शुचीनां श्रीमतां गेहे योगभ्रष्टो विराजते। अथवा योगिनामेव कुले भवति धीमात्मम् एतद्धि दुर्लभं तरं लोके जन्म ईदृशम्। तत्र तं बुद्धिसंयोगं लभते पूर्वदेहिकं यतते च ततो भूय संसिद्धो कुरु नन्दन। पूर्वाभ्यासेन रियते हि अवसो अपि सः जिज्ञासुरपि योगस्य शब्द ब्रह्माति वर्तते। यत्र मानस्तु योगी संशुद्ध किल्बिषे अनेक जन्म संसिद्धस्ततो याति परां गतिम्। तपस्विभ्यो अधिको योगी ज्ञानिभ्यो अपि मतोऽधिकः कर्मिभ्यश्च चाधिक्यो योगी तस्माद् योगी भवार्जुन। योगिनाम् अपि सर्वेषां मद्गतेनान्तर आत्मना श्रद्धावान् भजते यो मां स मे युक्ततमो मतः। Thank you, Prabhu and Mataji. Next, chapter 7 by Amara Mataji. Amara, Hare Krishna. yes. Yeah, chapter 7, Knowledge of the Absolute. Shri Bhagavana Uvacha Maya Saktamana Partha Yogam Yunjanmadashraya Asamshayam Samagram Mam Yatha Gnasasi Tachrunu Gnanam Te Aham Savijnanam Idam Vakshami Asheshatah Yagnatva Neha Bhuyo Anyajnatavyam Avashishyate मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मा वेत्ति तत्त्वतः भूमिरापो अनलो वायुः खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा अपरेयम् इतस्त्वम् अन्या प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद् योनिनि भूतानि सर्वाणि इति उपधारय अहं कृत्स्नस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वम् इदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामराग विवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वं तेषु ते मयि त्रिभिर्गुणमयैर्भावैर्सर्वम् इदं जगत् मोहित त्रिभिर्गुणमयैर्भावे एभिः सर्वम् इदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्
दैवीयेष गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमः मायया अपहृत ज्ञाना आसुरं भावमाश्रिता चतुर्विधा भजन्ते मां जनाः सुकृतिनो अर्जुन आर्तो जिज्ञासु अर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनो अत्यर्थम् अहं स च मम प्रियः उदाराः सर्व एवेते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामैस्तैस्तिरतज्ञानाः प्रपद्यन्ते अन्यदेवता तं तं नियममास्थाय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तः श्रद्धया अर्चितुमिच्छति तस्य तस्यां चलां श्रद्धां तामेव विदधाम्यहम् स तया श्रद्धा युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयेव विहितान् हितान् अन्तवत्तु फलं तेषां तत्त्वमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यते माम बुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतितानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तपः येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ते ब्रह्म तद्विदुः कृत्स्नं मध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मा साधियज्ञ च ये विदुः प्रयाणकाले च अपि च मां ते विदुर्युक्तचेतसः Thus ends Next, Adesh. Bhakti Vedanta 4 to 7 chapter of Srimad Bhagavad Gita and matter of knowledge of the Absolute. Chapter 8, Attaining the Supreme. Arjuna Vacha Kim Tad Brahma Kim Adhyatma Purushottama Adhibhuta Cha Kim Proktam Adidevam Kim Uchate Adiyagna Katham Kota Dehe Asmin Madhusudana Prayanakale Cha Katham Neo Asiniyatatma Bhi Shri Bhagwana Vacha Aksharam Brahma Paramam Svabhava Adhyatma Uchyate Bhuta Bhava Bhavakaro Visarga Karma Sanjita Adhibhuta Shiro Bhava Purushashchadi Devatam Adhiyagno Aham Evatra Deha Deha Bhatambara Antakale Chamameva Swaran Muktva Kalevara Yaprayati Samad Bhavam Yati Nasti Atra Samshaya Yam Yam Vapi Smaran Bhavam Tijitante Kalevaram Tam Tam Evati Kanteya Sadatad Bhava Bhavita Tasmat Sarveshu Kaleshu Mamanasmarayadya Cha Mayarpita Mano Buddhir Mamevi Evashyasi Asamshaya Adhyasya Yoga Yuktena Chetasa Nanyagamena Paramam Purusham Divyam Yati Partano Chintayam Kavim Puranam Anusashyataram Anorniyam Sam Anusmaridya Sarvasya Dataram Achintya Rupam Aditya Varnam Tamasa Parastat Prayana Kale Manasashalena Bhakta Yukto Yoga Balena Cheva Bruvor Madhe Parnam Evashya Samyak Satam Param Purusham Upeti Divyam Yad Aksham Veda Vido Vedanti Vishanti Yatayo
वितराग य इच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्षे सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्नि अध्यात्मना पर्णम् अस्थितो योगधारणम् ओम इत्ते अक्षरं ब्रह्म व्याहरन् माम् अनुस्मरन् य प्रयाति तज्जन्देहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यश तस्यहं सुलभः पार्थ नित्ययुक्तस्य योगिना पुनर्जन्म दुःखालयम् अशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः ब्रह्मा भुवना लोका पुनरवर्तिनो अर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद् ब्रह्म न विदुरात्रिं युगसहस्रान्तं देहो रात्रविदो जना अव्यक्तद्व्यक्तय सर्वा प्रभवन्ति आगमे रात्रि आगमे प्रलीयन्ते तत्र व्यक्त संज्ञके भूतग्रामस एव यं भूत्वा भूत्वा प्रलीयते रात्रि आगमे अव्यस्य पार्थ प्रभवति आगमे परस्तस्मात्तु भावो अन्यो अव्यक्तो अव्यक्तत् सनातना यः सर्वेषु भूतेषु नाश्यत्सु न विनश्यति अव्यक्तो अक्षरा इति युक्तस्ताम् अहु परमां गतिं यः प्रप्या न निवर्तन्ते तद् ताम परमं मम पुरुषाः स परा पार्थ भक्तलभ्यस्त्व अनन्यया यस्यन्तास्तानि भूतानि येन सर्वम् इदं ततम् यत्र काले अनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभा अग्निर्ज्योतिरः शुक्ला षण्मासा उत्तरायणम् तत्र पर्यत गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णा षण्मासा दक्षिणायनम् तत्र चन्द्र मते एकययाति अनावृत्तिम् अन्यनिवर्ते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वम् इदं विदित्वा योगी परं तानि उपेति चाद्यम् Thank you, Adish Prabhu and Amara Mataji. Next, chapter 9, Navina Krishna Prabhu. Hare Krishna, Prabhu. Hare Krishna. Yes, Prabhu. Chapter 9, the most confidential knowledge. Sri Bhagavan Uvacha Idam tu ego yatamam pravakshami anushuyave Jnana Vijnana Sahitam Yajñāstva Mokshashe Shubhat Raja Vidyam Rajaguham Pavitram Idamuttamam Pratyakshvamagamam Dharmam Susukam Kartuvavyayam Ashraddhana Purusha Dharmasya Parantapa Aprapyamam Nivartante Mrityu Samsara Vartani Maya Tadam Idam Sarvam Jagadavyaktamurtina Matsani Sarva Bhutani Nachaham Teshamastita Nachamastani Bhutani Pashyami Yogameshwaram Bhutabhrinnata Bhutaschu Mahatma Bhutabhavanam यथा सक्तोषितो नित्यं वायु सर्वत्र को महान् तथा सर्वाणि भूतानि मत्सानि उपदार्यः सर्वभूतानि कौन्तेय प्राकृतिं यान्ति मामिकं कल्पक्षये पुनस्तानि
कल्पजो विसृजाम्यहम् प्राकृतिं स्वामवस्तभ्य विश्वजामि पुनः पुनः भूतग्रामम् इमं कृष्णम् अवस्थं प्राकृतिं वशात् न च मस्तानि कर्माणि निबन्धन्ति धनञ्जय उदासीनवत् उदासीनम् अवस्थं तेषु कर्मसु मया दक्षेण प्राकृते सूयते याचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तये अवजानन्ति मामूढ मानुषं दानमाश्रितं परं भावमजानन्तो मम भूता महेश्वरम् मोघशमोघकर्माणो मोघज्ञानाविचेषसः राक्षसीं मासुरीं चैव प्राकृतिं मोहिनी स्थितः महात्मानस्तु मां पार्थ दैवीं प्राकृतिमाश्रितां भजन्ते अनन्यमनसो ज्ञात्वा भुक्तावस्थितं सततं कीर्तयन्तो मां यतन्तश्च दृढव्रतः नमस्सन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चापन्ने यजन्तो मामुपासते एकत्वेन प्रकृत्वेन बहुधो विश्वजाम्पुहम् अहं कर्तुरहं यज्ञ स्वताहम् अहमौषधम् मन्त्रोऽहम् अहमेवेद्यम् अहमग्निरहं हुतं पितामहस्य जगतो माता दाता पितामह वेद्यं पवित्रमोङ्कार ऋक्सामारजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासं शरणं सुहृत् प्रभवः प्रलयस्थानं निबध्नन्ति बीजमव्ययम् तपाहम् अहं वर्षं निकृजामि उदासीं च अमृतं चैव मृत्युश्च सच्चाहम् अर्जुन त्रैविद्यमां सोमपापूतपापां यज्ञे ईश्वा स्वर्गगतिं प्राप्नुयन्ते ते पुण्यमसेन्द्रसुरेन्द्रलोकम् अस्यन्ति दिव्यान् दिवि देवभोगान् ते त्वं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयीधर्मम् अनुप्रपन्नं गतागतं कामां कामा लभन्ते अनन्यास्यश्च चिन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽपि अन्यदेवता भक्त्या यजन्ति श्रद्धमान्वितां तेऽपि मामेव कौन्तेय यजन्ति अविधिपूर्वकम् अहमि सर्वयज्ञानां भोक्ता च प्रभु एव च न तु भामभिजानाति तत्त्वेन जानन्ति ते यान्ति देवा व्रतान् देवा पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्य यद्यान्ति मानवोऽप्यम् पत्रं पुष्पं फलं तोयं यो मे भक्ता प्रणश्यति तदहं भक्तिमापास्त्रम् अश्नामि बृहदात्मनाम् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुषु मदर्पणम् शुभाशुभार्पण एवं मोक्षसे कर्मबन्धने सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपासते समोऽहं सर्वभूतेषु न मे देशोऽस्थितप्रियः ये भजन्ति मां भक्त्या मयि चेषु अपि चेषु दुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्य सम्यक् व्यवसितो यतः क्षिप्रं भवति धर्मात्मा शाश्वतं शान्तिनिगच्छति कौन्तेय प्रतिजानेति न मे भक्तः प्रणश्यति मां हि पार्था व्यपाश्रिता येऽपि सोयोपयोपनीः स्त्रियो वैश्यस्तास्तूद्र तेऽपि यान्ति परां गतिं किं पुनः ब्राह्मणः पुण्यं भक्ता राजस्य तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व मां मन्मनो भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्ययुक्तात्माम् आत्मानं मत्परायणाः. Thank you, Navina Krishna Prabhu. Next, chapter 10 by Krishangi and Chaitanya. अथ दशमोऽध्याय विभूतियोगः श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुषुरगणाः प्रभवं न महर्षयः
अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजन्मनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टि तपोदानं यशो यशः भवन्ति भावभूतानां मत्त एव पृथग्विदाः महर्षयः सर्वपूर्वे चत्वारो मनवस्तथा मद्भावमानसा जाता येषां लोक इमः प्रजाः एतां विभूतियोगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधाभावसमन्विताः मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयन्ति ते तेषामेवानुकम्पार्थ महमज्ञानजं तमः नाशाय ज्ञानभोगस्तु ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वा ऋषयः सर्वे देवर्षिनारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्कृतं मन्ये यन्मां वदसि केशव न हि ते भगवान् यत्किं विदुर्देवानदानवः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तमम् भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्यायात्मविभूतयः याभिर्विभूतिभिर्लोकान् प्राप्यतिष्यसि कथं विद्यामहं योगिं स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तोऽसि भगवन्मया विस्तरेणात्मनो योगं विभूति च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राणानतः कुरु श्रेष्ठ नास्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताश्रयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वेत्तेषो यक्षराक्षसां वसुनां वावनश्चास्मि मेरुषिहरिणामहं पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां विपुरहं गिरामस्य जलाक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैःश्रवश्मश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां
च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्प सर्पाणामस्मि वासुकी अनन्तश्चास्मि नागानां वरुणो यादसामहम् पितृयायमिना चास्मि यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहम् मृगाणां च मृगेन्द्रहं वैनतेयश्च पक्षिणां पवतामस्मि श्यामशस्त्रभृतामहम् झषाणां मकरश्चास्मि स्रोतश्चास्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवार्जुन अध्यात्मविद्यानां वादः प्रवदतामहम् अक्षराणामकरोऽस्मि द्वन्द्वसामासिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतो मुखः मृत्युः सर्वतरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिर्षीवाक्षनारीणां स्मृतिर्मेधा तिक्षमा बहुः साम्ना तथा साम्ना गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहम् जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्वं तामहम् ऋषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनां कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्छापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यस्तां मया भूतं चराचरम् नानन्दोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्विभूतिवत्सर्वं श्रीमद्विरचितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशुसम्भव अथवा बहुनैतेन कियातेन तवार्जुन विष्टभ्याहमिदं कृष्णम् एकांशेन स्थितो जगद ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। Thank you very much, the wonderful family there. Next is by Anika. No, I think from me. Yes, you are there. Yes, sorry, I skipped. Chaitanya Kishore Prabhu, chapter 11. Yes, continue. अथैकादशोऽध्यायः विश्वरूपदर्शनयोग अर्जुन उवाच मदनुग्रहाय परमं गुह्यमाध्यात्मसंहितं यत्त्वं योक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्यौहितूकानां श्रुतौ विस्तरशो मया तत्त्वतः कमलपत्राक्ष महात्म्यामपि चाव्ययम् एवमेतत्तत्त्वमन्नं भक्तानां परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् विश्वनो मरुतस्तदा बहुनस्तृष्टपूर्वाणि पश्चाश्चर्याणि भारत इहैकस्थं जगत्कृत्स्नं पश्चात् सचराचरम् मम देहे गुडाकेश यच्चान्यात् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुं नेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्
संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकालिव्यवर्णम् दिव्यानेनोदितायुधम् दिव्यमालाम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तम् विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युतपृथ्यथा यदि भासदृशी सा स्यात् भासतस्य महात्मना तत्रैकस्थं जगत्कृष्णं प्रविभक्तमनेकधा अपश्च देवदेवस्य शरीरे पाण्डवस्तरा ततः स व्यस्मयाविष्टो हर्षरो धनञ्जय प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवान् तव देवदेहे सर्वान् तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं वृष्णीर्निर्वाणरुद्रांश दिव्यान् अनेकबाहुधरवक्त्रनेत्रं पश्यामि त्वां सर्वनमन्तरूपं नानन्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दूरदृश्यं समन्तात् दीप्तानलार्काद्विप्रमेयं त्वमक्षरं परं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादितं यादमन्तवीर्य मनन्तबाहु शशिशूर्यनेत्रं पश्यामि त्वां दीप्तहुताक्षवक्त्रं स्वतेजसा विश्वमिदं तपन्तं धावा पृथिव्योरिदनन्तरं हि व्याप्तं ततैकेन दिशश्च सर्वा दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयः प्राव्यथितं महात्मान् अमीहि त्वां सुरसङ्घा विशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः स्तुन्वन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्या विश्वेश्विशो मारुतश्चोष्यपाश्च गन्धर्वदाक्षासुरसिद्धसङ्घा वीक्षन्ते त्वां विश्वमनन्त चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहुतरं बहुदं श्राकरालं दृष्ट्वा लोकः प्रथितात्मा समाहं नभस्पृष्टं दीप्तमनेकवक्त्रं व्याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्राव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालान् सन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां दासरष्ट्रस्य पुत्र सर्वे सहैवावनिपालसङ्घै भीष्मो द्रोणं सूतपुत्रस्तथासौ सहास्यदीयैरपि योद्धमुख्यैः वक्त्राणि ते त्वारमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्वलग्ना दशनन्तरेषु सदृश्यन्ते चूर्णैतमातसङ्घैः यथा नदीनां बहवम्बवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तमामि नरलोकवीरा विशन्ति वक्त्राण्यभिवज्ज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समुद्रवेगा तथैव नाशाय विशन्ति लोका तवापि वक्त्राणि समुद्रवेगा लेलिहस्ये ग्रसमानं समन्ता लेलोकान् समग्रान् वदैर्ज्वलद्भिः तेजोभिवापूर्य जगत् समग्रं
भासस्तवोग्रा प्रतिपन्ति विष्णो आख्याहि मे तो भवानुरुग्र नमोऽस्तु ते देव प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यम् न हि प्रजानापि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् स्मामातुर्हि प्रवृत्ता ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिता प्रतिनिर्गेषु योद्धा तस्मात् यशो लभस्व जित्वा शत्रून् भुङ्क्ष्वं राज्यं समुद्धम् मयैवेते निहता पूर्वमेव निमित्तमात्रं भव साव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यापि योधवीरान् मया हस्तां स्वं जयिमा व्यतिष्ठा युद्धस्व चेतासि रणे सपन्तान् संजय उवाच एतत् सृष्टं वचनं केशवस्य कृताञ्जलिर्वेपमाना किरीटी नमस्ते कृत्वा भूय एव कृष्णं सद्गद्गतं भीता प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहस्यानुरज्यते च राक्षसी भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गान् कस्माच्च तेनानमरेत् महात्मान् गरीयसे ब्राह्मणोपाधिकत्वे अनन्तदेवेश जगन्निवास त्वमक्षरं सततमव्ययत् तन्मामदेव्यात् देवपुरुषपुराण त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपं वायुर्मग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रतिपामहश्च नमो नमस्ते स्तुमसत्र कृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्ताद् हृदस्ततेस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तवीर्यामितवाक्रमस्तं सर्वसमाप्तोषि ततोऽसि सर्वा सखेति मत्वा प्रसभं ययुक्त हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादा प्रमयेन वापि यच्छावहासार्वसतोऽसि विहारयस्तैयद भोजनेषु एको तवाप्याच्युततमक्षं तस्माक्षणे त्वामहं रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूजस्य गुरुगरीयान् न तत्त्वमोक्षात् भवतिकत्कृतोऽन्यो लोकत्रयेत्या प्रतिभा प्रभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सखे सखेयु प्रिया प्रिया हारसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रभावो भव विश्वमूर्ते श्रीभगवानुवाच मय्या प्रसन्नेव तवार्जुनेदं रूपं परं दर्शितमाद्योगात् तयोमयं विश्वगतं जन्मे त्वदन्येन दृष्टपूर्वं न वेदयज्ञानदानैर्न दानैः न च क्रियाभिः न तपोभिरुग्रैः एवं रूपः शक्य अहं न लोके द्रष्टुं त्वदन्ये कुरु ब्रवीर मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरविदृढमेदं व्यपेतिभिप्रीतमना पुनस्त्वं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्थर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूय आश्वासयामास च पीतमेनं
भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुनवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेता प्रकृतिं गतः श्रीभगवानुवाच तद्दुर्दर्शमिदं रूपं दृष्ट्वा नासि यन्मम देवा अपस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन चेज्जया शक्यमेवं विदो द्रष्टुं दृष्ट्वा नामसि मां यथा भक्त्या त्वदन्यया शक्या अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृतमत्परमो भक्तः सङ्गवर्जिता निर्वैर सर्वभूतेषु यशर्मामेति पाण्डवः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः हरि ओम्। Thank you so much to all of you. Chaitanya Kishore Prabhu, Krishangi, Chaitanya, and Karnika Gopika Mataji. Thank you. So now, chapter 12, Anika Datta. अर्जुन उवाच एवं सततयुक्ता ये भक्तस्त्वं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमा श्रीभगवानुवाच मायवेषा मनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्योपेतस्ते मे युक्ततमा मता ये त्वाक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थम् अचलं ध्रुवम् संयम्येन्द्रियग्रामं सर्वत्र समबुद्धया ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मायावेशितमे चेतसाम् मायेव मन आदत्स्व मायि बुद्धिं निवेशय निवसिष्यासि मायेव अत ऊर्ध्वं न संशयः अथ चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽपि असमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि अतैतदपि असक्तोऽसि कर्तुं मद्योगाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानम् अभ्यासाच् ज्ञानाद् विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागच्छन्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मेत्ता करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मान्नुद्विजते लोको लोकान्नुद्विजते च यः हर्षमर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षः सुचिर्दाक्षः उदासीनो गतात्म्यता सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति
शुभाशुभा परित्यागी भक्तिमान्या समे प्रिया समशास्त्रौ च मित्रे च तथा मानापमानयो शीतोष्णा सुखदुःखेषु समसङ्गविवर्जिता तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेता स्थिरामतिर्भक्तिमान् मे प्रियो नरः ये तु धर्मामृतम् इदं यथोक्तं पर्युपासते श्रद्धादानमत्परमा भक्तस्तेऽतीव मे प्रिया. Thank you, Anika. Thank you so much. Next, chapter 13 by Agrim and Shrestha. अर्जुनवाच प्राकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुम् इच्छामि ज्ञानं ज्ञेयं च केशव श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रम् इत्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ तद्विदः क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यद्रच्च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समसेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधे पृथक् ब्रह्मसूत्रपदेशैव हेतुमद्भिर्विनिश्चितः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचरः इच्छा द्वेषः सुखं दुःखं सङ्गतश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारम् उदाहृतम् अनानित्यम् अनामित्वम् अहिंसा शान्तिरर्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मा विनिग्रहः इन्द्रियाणि वैराग्यम् अहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् पुत्रधारादिषु आदित्यं च समचित्तत्वम् इष्टानि सोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् आरतिर्जनसंसदि अध्यात्मज्ञाननित्यव्यं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यद् अतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वं व्रतमनुसृते अनादिमत्परं ब्रह्म न सत्तन्न सदुच्यते सर्वचापानिपादं तत् सर्वतोक्षिशिरोमुखं सर्वदा मल्लोके सर्वम् अव्रत्य तिष्ठति सर्वेन्द्रियागुणाभासं सर्वेन्द्रियाविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बाहिरन्तश्च भूतानाम् अचरं चरम् एव च सूक्ष्मत्वत् तदविज्ञेयं दूरस्थं च केचित् अविभक्तं च भूतेषु विभक्तम् एव च स्थितं भूतभक्त च तज्ज्ञेयं ग्रासिष्णु प्रभवष्णु च ज्योतिषम् अपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा नान्यं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्राकृतिं पुरुषं चैव विद्यनादिरुभावपि विकारंश्च गुणंश्चैव विद्धि प्राकृतिसम्भवान्
कार्य कारण कर्तव्ये हेतु प्राप्तिरुच्यते पुरुष सुख दुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो हि भुङ्क्ते प्राप्तिजन्मगुणान् कारणं गुणसङ्गोऽस्य सद् असद्योनिजन्मसु उपादत्सष्टानुमन्तश्च भारतभोक्ता महेश्वरा परामात्मेति चाप्योक्तो देहेऽस्मिन् पुरुषः परः या एवं वेति पुरुषं प्रकृतिं च गुणे सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मानि पश्यन्ति केचित् आत्मनम् आत्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्वितेवमज्ञन्तः श्रुत्वन्मभ्येभ्योपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणः यावत् सञ्जयते किञ्चित् सत्त्वं स्थावर जङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठातं परमेश्वरं विनाश्यत्स्व अविनाश्यन्तं यः पश्यति पश्यति समं पश्यन् हि सर्वत्र समविष्टम् ईश्वरं नाहि नस्ति आत्मनात्मानं ततो याति परं गतिं प्राकृतेव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूता पृथग्भावम् एकस्थम् अनुपश्यति तदेव च विस्तारं ब्रह्म सम्पादयति तदा अनादित्वं निर्गुणात् गुणात्वात् परमात्म्यम् अव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लप्यते यत् सर्वगतं संस्याद् आकाशं नोपलिप्यते सर्वत्र विद्यते तथात्मा नोपलिप्यते यथा प्रकाश कृष्णं लोकम् इमं रवि क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्र क्षेत्राग्नयोरेवम् अन्तरं ज्ञानचक्षुषा भूत प्राकृति मोक्षं च ये विदुर्यान्ति ते परम्. Thank you, Shrestha and Agrim and family. Thank you so much. Next, chapter 14 by Paramatma Prabhu. हरे कृष्ण प्रभु। श्री भगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिं वितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलया न व्यथन्ति च मम योनिर्महद्ब्रह्मा तस्मिन् गर्भं दधाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेया मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता सत्वं रजस्तम इति गुणा प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसंगेन बध्नाति ज्ञानसंगेन च नघा रजो रागात्मकं विद्धि तृष्णासंगमसमुद्भवम् तन्निबध्नाति कौन्तेया कर्मसंगेन देहिनम् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्रापेस्तन्निबध्नाति भारत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयति
सत्त्वमित्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजसत्त्वं तदमैश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याद् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभा अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं यान्ति देहभृत् तदोत्तमविदां लोकान् मलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढो योनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वा संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भगवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसा जगन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः ज्ञान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गगैस्त्रीन् गुणानेतानतीतो भवति प्रभो किमाचारः कथं चैस्तां स्त्रीन् गुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येवं योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्ट्राश्मकाञ्चनः तुल्या प्रिया प्रियो धीरस्तुल्या निन्दात्मसंस्तुतिः मानापमानयोस्तुल्यास्तुल्यो मित्रारिपक्षयो सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो अव्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्येतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च हरे कृष्ण Thank you so much, Paramatma Prabhu. Next, chapter 15 by Nitai and Gaurangi Amin. अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतस्तस्य शाखा गुणप्रवृद्धा विषयप्रवाला अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्य ततोपलभ्यते नान्तो न चादिर्न सम्प्रतिष्ठा अश्वत्थमेनं सुविरुद्धमूलम् असङ्गशस्त्रेण दृढेन चित्वा तदा पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्तयः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोष
अध्यात्मनित्या विनिवर्तकामा द्वन्द्वे विमुक्ता सुखदुःखसंज्ञैर् गच्छन्त्यमूढा पदमव्ययं तत् न तद्भाषयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूता सनातनः मनःशास्त्राणि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रमतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायन् विषयानुपसेवते उत्क्रमन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मना विस्थितं यतन्तोऽपि कृतात्मानो नैनं पश्यन्ति चेतसः यदादित्यगतं तेजो जगद्भाष्यते अखिलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विधिमामकं गामविश्य च भूतानि धारयाम्यमोजसा पुष्णामि च सुधि सर्वा समभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितं प्राणपानसमायुक्ता पचाम्यन्नं चतुर्विधं सर्वस्य चाहं विधिशन्यविष्टो मत्ता स्मृतिर्ज्ञानमपोहनं च वेदेषु सर्वैरहमेव वेद्यो वेदान्तकृद्वेदपदेव चाहं द्वाविमा पुरुषा लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कुतोऽस्ताक्षर उच्यते उत्तमा पुर अस्त्वन्य परमात्मेति धारता यो लोकत्रयमाविश्य बिभ्रति व्यय ईश्वरः अस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवम् असम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारतः इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् सत्कृतकृतश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। Thank you so much, Nitai and Gaurangi. Next, chapter 16 by Yashvika. Hare Krishna. श्रीभगवानुवाच अव्ययं सत्त्वसंस्वाधुर्ज्ञानयोगव्यवसितिः दानं दमश्च यज्ञश्च स्वेद्यस्ताप अर्जवनम् अहंसा सत्यम् अक्रोधश्च तयग्शान्तिरपशुनं दयाभूतेश अलोपूर्वं मर्ध्वं हिरिरचलपम् तेजस्मं धृतशुचम् अद्रोहो नातिमन्त्या भवन्ति सम्पदं दैवम् अभिजित्य भारत दम्भो दर्पो विमनश्च क्रोधपुरुषम् एव च अज्ञानं च विजातीस्य पार्थ सम्पदम् आश्रयम् दैव सम्पद् विमोक्षस्य निबध्नासुरिमता माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूता सर्गौ लोकेऽस्मिन् दैव असुर एव च दैवो विस्तरस्य प्रोक्ता आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुरः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठन्ते जगद् आहुरनीश्वरम् अपरस्परसम्भूतं किं यन्यत् कामहैतुकम् एतं दृष्टिम् अवस्तभ्य नाशात्मानुपबुद्धया प्रभवन्ति उग्रकर्माणा क्षयाय जगतो हितः
कामम् आश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वशात् ग्रहान् प्रवर्तन्ते शुचिव्रताः चिन्ताम् अपरिमेयां च प्रलयन्तामुपाश्रिताः कामोपभोगपरमा एतावद् इति निश्चितः आशापाशशतैर्बद्धा कामक्रोधपरायणाः इहन्ते कामभोगार्थम् अन्यार्थसञ्चयान् इदमाद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुर्हनिष्ये चापरानपि ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बलवान् सुखी आद्योऽभिजानवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य इति अज्ञानविमोहिताः अनेकचित्ता विभ्रान्ता मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धा धानमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेन विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मा परदेहेषु प्रद्विषन्तो भयासुखाः तानहं द्विषता क्रूरान् संसारेषु नराधमान् क्षिपामि अजस्रम् अशुभान् आसुरीष्व एव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्ति अधमां गतिम् त्रिविधां नरकस्येदं द्वारं नाशनमात्मनः काम क्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत् एतद्विमुक्त कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरति आत्मना श्रेयस्ततो यान्ति परां गतिम् यः शास्त्रविधिम् उत्सृज्य वर्तते कामकारतः न सा सिद्धिम् अवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं परं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि. Thank you so much, Yashvika and Priyacharan Mataji. Thank you. Next, it's up to our boy Kirtanaya Gaura, chapter 17. Okay. Chapter 17, the divisions of sage, Shraddha, Traya, Vibhaga, Yoga, Atta Saptadasho Adhyayaha. Arjuna Uvacha. Arjuna Uvacha, Yesha Savidam Ussajya, Yajante Shraddhayanvitaha, Tesham Nishta Tukra Krishna Sattvam Ahorajastamaha. Shri Bhagavan Uvacha, Trivida Bhavati Shraddha, Dehinam Sa Svabhavaja.
सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत श्रद्धायो यं पुरुषो यो यक्षद्धा स एव स यजन्ते सात्विका देवान् रक्षांसि राजसः प्रेतान् भूतागणांश्चान्ये यजन्ते तामसजानः अशास्त्रं विहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षन्त्यन्त शरीरस्थं भूतग्रामम् अचेतसः मां चैवान्तः शरीरस्थं तान् विद्धि आसुरनिश्चयान् आहारस्तु वापि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां वेदान् इमं शृणु आयु सत्त्वबलारोग्य सुखप्रीतिविवर्धनः रसस्निग्धस्थिरा आहार सात्विका प्रियः कट्वमललवन्त्युष्णा तीक्ष्णा रुक्षा विदाहीनः आहारा राजसस्येष्टा दुःखा शोकामया प्रदः यातायामं गता रासं पुतिपर्युषितं च यत् उच्छिष्टम् अपि चामेध्यं भोजनं तामसा प्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधिदिष्टो य युज्यते यस्ताव्यमेवेति मनः समाध्याय स सात्विकः अपि संजातु फलं दम्भार्थमपि चैव यत् युज्यते भारता श्रेष्ठा तं यज्ञं विधिराजसं विधिहीनम् आश्रितानां मन्त्रहीनम् अदाक्षिण्यं श्रद्धं विरहितं यज्ञं तामसं परिचक्षते देवाद्विजा गुरु प्राज्ञा पूजानं शौचम् आर्जवम् ब्रह्मचार्यम् अहिंसा च शरीरं तपोच्यते अनुद्वेगाकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वन्मायं तपोच्यते मना प्रसाद सौम्यत्वं मौनम् आत्मा विनिग्रहः भावसंशुद्धि इत्येतत् स्तम्भो मानसमुच्यते श्रद्धया पर्यतप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्ते सात्विकं परिचक्षते सत्कर्मपूजार्थं तपोदम्भेन चैव यत् क्रियते तद् इह प्रोक्तं राजसंचलादुवं मूढगृहेणात्मनो यत् पीडया क्रियते तपः पारायणोत्साधनार्थं वा तत्तामसमुदाहृतं दातव्यम् इति यद्दानं दीयते अनुपाकिने देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तुपाक्योपकारार्थं फलम् उद्दिश्य पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम् आदेशकाले यद्दानं
अपात्रेभ्यश्च दीयते असत्कृतम् अवर्णतं तत्तामसम् उदाहृतम् ॐ तत्सत् इति निर्देशो ब्राह्मणस्ति विदा स्मृतः ब्राह्मणस्तेन वेदश्च यज्ञश्च विहिता पुरा तस्माद् ॐ इत्य उदाहृत्य यज्ञदानतपाक्रियः प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां तद् इत्यनभिसन्धाय फलं यज्ञातपक्रियः दानक्रियश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे सत् इति तत् प्रयुज्यते परशास्त्रे कर्माणि तथा सत्शब्दप्रयुज्यते यज्ञे तपश्च दाने च इति चोच्यते कर्म चैव तदर्थीयं सद् इत्येव विधीयते अश्रद्धया हुतं दातं तपस्तप्तं क्रियतं च यत् असद् इत्युच्यते पार्थ न च तत् प्रेत्य न इह. Thank you so much, Kirtaniya Gaura and Mataji. तत्सदिति श्रीमद्भगवद गीता सु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे श्रद्धायां विभाग योग नाम सप्तदशोऽध्यायः. Thank you so much. Now, Hare Krishna. Wonderful. Next, 18th last chapter by Chaitanya Priya Prabhu and Preeti Sundari Mataji. Chapter 18. Arjuna uvacha sannyasasya mahabaho tatvichhami veditum tyagasya cha rishikesha prutakesini sudana. Shri Bhagavan uvacha kamyanam karmanam nyasam sannyasam kavayo vidu sarva karma phala tyagam prahustyagam vichakshana. त्याज्यं दोषावदित्येके कर्म प्राहुर्मनीषिणा यज्ञदान तपः कर्म न त्याज्यम् इति च अपरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमम् त्यागो हि पुरुषव्याघ्र त्रिविधा संकीर्तिता यज्ञदान तपः कर्म न त्याज्यं कार्यमेव यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानि इति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु संन्यास कर्मणो नोपपद्यते मोहात्मस्य परित्यागस्तामस परिकीर्तितः दुःखमित्येव यत्कर्म कार्यक्लेशभयात्यजेत् स कृत्वा राजसं त्यागं न एव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगत्यक्त्वा फलं च एव सत्यागं सात्विको मतः न दृष्टि अकुशलं कर्म कुशलेन अनुसजते त्यागी सत्त्व समाविष्ट मेघा विच्छिन्न संशय
न हि देहभृता शक्यं त्यक्तुं कर्माणि अशेष यस्तु कर्म फल त्यागी सत्यागी त्यागीते अनिष्टम् इष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यागिनां प्रेत्य न तु सन्न्यासिनां कवचित् पञ्च एतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विद्युन् विविधाश्च पृथक् च एष्टा देवं च एवत्र पञ्चमम् शरीरवाक् मनोभि यत् कर्म प्रारभते नर न्यायं वा विपरीतं वा च एते तस्य एतव तत्र एवं सति कर्तारम् आत्मानं केवलं तु यः पश्यन्ति अकृतबुद्धिवात् न स पश्यन्ति दुर्मति यस्य न अहङ्कृतभाव बुद्धि यस्य न लिप्यते हत्वा अपि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविध कर्म संग्रह ज्ञानं कर्म च कर्ता च त्रिविध गुणभेदता प्रोच्यते गुणसाङ्ख्येन यथा वृक्षमृतान्यपि सर्वभूतेषु येनेकं भाव अव्ययम् अक्षिते अविभक्तं विभक्तेषु तज्ज्ञानं विति सात्विकम् पृथक्त्वेन तु यत् ज्ञानं नानाभावान् पृथक् विद्वान् वेत्ते सर्वेषु भूतेषु तत्त्वज्ञानविधि राजसम् यत् तस्मन् एकस्मिन् कार्ये सक्तम् अहेतुकम् अतत्त्वार्थवेद अल्पं च तत् तत्साम् उदाहृतम् नियतं संगरहितम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म कृतं यत् तत्सात्विकम् उच्यते सात्विक उच्यते यत्तु कामैतुष्ण कर्म स अहङ्कारेण वा पुनः क्रियते बहुलायासं तत् राजसम् उदायतम् अनुबन्धनं क्षयं हिंसाम् अनपेक्ष्य च पौरुषम् मोहात् आरभ्यते कर्म यत् तत् तामसम् उच्यते मुक्तसंग अनहमादि धृति उत्साह समवन्ति सिद्धि असिद्धियो निर्विकार कर्ता सात्विक उच्यते रागी कर्म फल प्रेप्सु लुब्ध हिंसा आत्मक असुचि हर्ष शोक अन्विन्ति कर्ता राजस परिकीर्तिता अयुक्त प्राकृत स्तब्ध सठो निष्कृतिक अलस विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धे भेदं धृते च एव गुणत्रिविधं शृणु प्रोच्यमानम् अशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्य अकार्ये भय अभये बन्धनं मोक्षनं च या वेति बुद्धि सा पार्थ सात्विकी यया धर्मम् अधर्मं च कार्यं च अकार्यम् एव च यथावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्मम् इति या मन्यते तामसा आवृता सर्व अर्थान् विपरीतान् बुद्धि सा पार्थ तामसी भूतया यया धारयते मन प्राण इंद्रिय क्रिया योगेन अविचारिण्या धृति सा पार्थ सात्विकी यया तु धर्म काम अर्थान्
धूर्तया धारयते अर्जुन प्रसंगेन फल आकांक्षी धूति सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदम् एव च न विमुच्यते दुर्मेधा धूति सा पार्थ तामसी सुखं तु इदानीं त्रिविधं शृणु मे भरतऋषभ अभ्यासात् रमते यत्र दुःख अन्तं च निगच्छति यत् तत् अग्रे विषम् इव परिणामे अमृत उपमम् तत् सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजम् विषय इन्द्रिय संयोगात् यत् तत् अग्रे अमृत उपमम् परिणामे विषम इव तत् सुखं राजसं स्मृतम् यत् अग्रे च अनुबन्धे च सुखं मोहनम् आत्मनम् निन्द्रा आलस्य प्रमाद उत्थं तत् तामस उदाहृतम् न तत् अस्ति पृथिव्याम दिवि देवेषु वा पुनः सत्त्वं प्रकृति जे मुक्तं यत् एवि स्यात् त्रिभिः ब्राह्मण क्षत्रिय विषां शूद्रां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवे गुणे सम्मदं तपसोचं क्षान्ति आर्जवम् एव च ज्ञानं विज्ञानम् आस्तिक्यं ब्रह्म कर्म स्वभावजम् शौर्यं तेज धृति दाक्ष्यं युद्धे च अपि पलायनं दानम् ईश्वर भावश्च क्षात्रं कर्म स्वभावजम् कृषि गोरक्ष वाणिज्यं वैश्य कर्म स्वभावजम् परिचर्या आत्मकं कर्म शूद्रस्य अपि स्वभावजम् स्वे स्वे कर्माणि अभिरत संसिद्धं लभते स्वकर्म निरतसिद्धिं यथा विदन्ति ततः शृणु यत् प्रवृत्ति भूतानां येन सर्वमिदं इत्थं स्वकर्मणात्मभ्यश्च सिद्धिं विदन्ति मानव श्रेयान् स्वधर्म विगुण परधर्मात् सुअनुष्ठितात् स्वभावनियतं कर्म कुर्वन् न आप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषम् अपि न त्यजेत सर्व आरम्भा हि दोषेण धूमेन अग्नि इव आवृता असक्त बुद्धि सर्वत्र जितात्मा निष्कर्म सिद्धं परमां संन्यासेन अधिगच्छते सिद्धिं प्राप्त यथा ब्रह्म तथा आप्नोति निबोध मे समासेन एव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्धया विशुद्धया युक्त धृत्या आत्मनं नियम्य च शब्द आदीन विषयान् त्यक्त्वा रागद्वेषो विदुष्य च विवक्तसेवी लघु आसी यत् वाक् काय मानस ध्यान योग पर नित्यं वैराग्यं समुपाश्रितम् अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममं शान्तं ब्रह्म भूयाय कल्पते ब्रह्मभूत प्रसन्न आत्मा न शोचति न कांक्षति सम सर्वेषु भूतेषु मत भक्ति लभते परां भक्त्या माम अभिजान्ति यावन् यश्च अस्मि तत्त्वतः तत्मामं तत् ज्ञात्वा विशते तत् अनन्तरम् सर्वकर्माणि अपि सदा पूर्वान् मत व्यापश्रय मत प्रसादात् आप्नोति शाश्वतं पदम् अव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मतः
बुद्धियोगम् उपाश्रित्य मतचित्ता सततं भव। मतचित्त सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि। अथ चेतत्वम् अहङ्कारात् न श्रूयसि विनक्ष्यसि। यत् अहङ्कारम् आश्रित्यं न युयोत्से इति मन्यसे मिथ्या एष यशाय ते प्रकृति त्वां निश्चुप्स्यति। स्वभावेन कौन्तेय दीप्तस्वेन कर्मणा कर्तुं न इच्छसि यत् मोहात् करिष्यसि अवस अपि तत्। ईश्वर सर्वभूतानां हृदयेषु अर्जुन तिष्ठति। भ्रामयान् सर्वभूतानि यन्त्र आरूढनि मायया। त्वम् एव शरणं गच्छ सर्वभावेन भारत। तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। इति ते ज्ञानम् आख्यातं गुह्यातं मया। विमृश्य एतत् अशेषेण यथा इच्छसि तथा कुरु। सर्वगुह्यतं भूय शृणु मे परमं वच। इष्ट असि मे दृढम् एततो वक्ष्यामि ते हितं। मन्मना भक्तो मत्याजी मां नमस्कुरु। मामेव सत्यं ते प्रतिजाने प्रियोऽसि मे। सर्वधर्मान् परित्याज्य माम् एकं शरणं व्रज। अहं त्वं सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। इदं ते न तपस्काय न भक्ताय कदाचन। न अशुशुवे वाच्यं न च मामय अवस्यति। य इदं परमं गुह्यं मद्भक्तेषु अभिधारयिष्यति। भक्तिमयि परां कृत्वा माम एव एष्यति असंशय। न च तस्मात् मनुष्येषु कश्चित् मे प्रियकृतं भवितानश्च मे तस्मात् अन्य प्रियतर भुवि। अद्यस्यते च य इमं धर्मयं समादम् आवयो। ज्ञानयज्ञेन तेन अहम् इष्टस्यामि इति मे मतिः। श्रद्धावान् अनुसूय च शृणुयात् अपि य नर स अपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम्। कचित् एतत् श्रुतं पार्थ त्वया एक अग्रेण चेतसा। कचित् अज्ञान सम्मोहा प्रणष्टते धनञ्जय। अर्जुन उवाच नष्टमोहं स्मृति लब्ध्वा त्वत्प्रसादात् मया अच्युत। स्थितस्मि गतसन्देहः करिष्ये वचनं तव। संजय उवाच इति अहं वासुदेवस्य पार्थस्य च महात्मनः संवादम् इमम् अश्रोषम् अद्भुतं रोमहर्षणम्। व्यासप्रसादात् श्रुतवान् एतत् गुह्यम् अहं परमम्। योगं योगैश्वरात् कृष्णः साक्षात् कथयत् स्वयं। राजन् संस्मृत्य संवृत्य संवादम् इमम् अद्भुतं। केशव अर्जुनयो पुण्यं रस्यामि च मुहुर्मुहुः। तच्च संस्मृत्य रूपम् अति अद्भुतं हरे विस्मय मे महान् राजन्। रश्यामि च पुनः पुनः। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीविजयो भूति ध्रुवानिति मतिः मम। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीविजयो भूति ध्रुवानिति मतिः मम। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर
तत्र श्रीविजयो भूते ध्रुवानिति मम. આ પ્રમાણે શ્રીમદ ભગવદ ગીતાના ઉત્સાહ ત્યાગની પૂર્ણતા એ નામના 18મા અધ્યાય પરના ભક્તિ વેદાંત ભાવાર્થ પૂર્ણ થાય છે. હરિ બોલ. Thank you so much. Thank you so much, Chaitanya Prabhu and Preeti Sundari Mataji. And thank you all for kindly participating. Now I would like to turn over to Balaram Prabhu for some concluding inspiring words for this yajna. Hare Krishna. Thank you very much. I mean, this whole recitation was, I'm not sure for others, but personally for me was very purifying. One of the important angas of bhakti, which Rupa Goswami has so wonderfully given, one of them is which is called stava part. Basically means recitation of verses glorifying the Supreme Lord, verses from the Vedas, Srimad Bhagavatam, Bhagavad Gita is also the words that were directly spoken by the Lord. There is a very interesting story. I'll speak for a minute. Very inspiring, because most of us who have recited the verses, there is immense benefit, because usually the way the psychology works is we will not endeavor put our hearts, put our energy into something when we don't see something tangible. And the same applies for spirituality as well, because most of the time we are looking for something that will make us happy, something that will energize us into doing something, something that will motivate us. So we are always looking for something that will help us. It's always, what is in it for me? So this recitation, no doubt there is spiritual benefit, but at the same time, there are many interesting things that can happen. Some of us can realize it instantly. Some of us will take a lot of time, many lifetimes. There is a very interesting story in Padma Puran, which Vyasadeva narrates. And the story is about one couple, one wonderful couple. Wonderful in one sense, because typically, like in Grahasthashram, we see there is one person who does most of the talking and the other person has to listen. Now, in this case, in this particular story, in Padma Puran, the wife used to do a lot of talking. And she used to do a lot of talking, and that would disturb the husband a lot. So one day, the husband went to the nearby doctor. In those times, again, this is a Puranic story, so like a Vaidya. He went and he said, what, my wife talks in the night, my wife talks during the day, and I see that sometimes she talks more in the night while she's sleeping, and that's causing me a lot of disturbance. So the doctor said, if you let her talk during the day, she won't talk in the night. So why don't you let her speak as much as she wants during the day, so in the night you'll have a peaceful sleep. But again, that was on the humorous side. But so what happened, because of her nature, she used to talk so much. When she left her body, her karma fructified, and then she took her next birth as a bird. Because the bird, they keep chirping, because Krishna explains, right? Yam yam vapi smaranam bhavam. How and what consciousness or what state of mind you leave this body, that state you will achieve. There's no doubt about it, Krishna says in the 8th chapter. So naturally, because of her nature, she was so talkative. She took birth as a bird, and she was reaping, or she was, her prarabdha in that bird. She was roaming around, and one day while she was roaming, she came and hit a tree. There was this huge, long, tall tree, and she hit it, and then she fell down. And she basically landed. There was a skull underneath the tree. There was a empty open skull, and that skull had some water because of some rain or some Vyasadeva doesn't mention that details. There was the skull was filled with water. This bird she fell down and then just
dropped on that skull, which is filled with water. And miraculously, what happens is as soon as the bird touched that water, the bird assumed a beautiful four-round form and then proceeded to the spiritual worlds. Now, anytime such a things happen, there are souls who are very tuned into something that is, we call it amazing or adbhut. In this case, this was fascinating. So there were rishis nearby, caves, they were meditating. They saw this, amazing scene, that here is this one bird, sinful in one way, fell into this, skull filled with water. And as soon as they touched the water, the bird assumed this four-armed form and went back to the spiritual world. Very astonishing. So they asked this question to Vyasadeva, who's, by the way, writing this story in Padma Puran. They asked this question. He said, hey, what happened? What is so special that this bird fell into this in the skull that was filled with water and assumed this four-arm form when went back to the spiritual world? So Vyasadeva told this skull that the bird landed in, it was a skull of a person who recited Bhagavad Gita for his entire life. For his entire life, he made it a point that he recited verses daily from Srimad Bhagavad Gita. Because of the recitation of these verses, this person developed so much piety that his body was completely spiritually surcharged. There was so much potency in his bones that when the rainfall fell and got collected in the skull, that water developed so much power that it liberated this bird that came and fell into that water. So Vyasadeva, in this section of Padma Puran, he is concluding, he is basically mentioning the power of recitation of Bhagavad Gita verses. Right? I saw many children who are reciting. It is so amazing, so nice to see kids reciting these verses, because this will save them tomorrow as they grow and take on the journey in their own ways towards Krishna. This recitation of verses will no doubt help them. Just imagine the power of these verses, that even the bones, the body, the bones get so surcharged with spiritual potency that anything that comes in contact with them also get spiritually surcharged. And that is what Vyasadeva told the rishis, the sages who inquired from him about this amazing episode, amazing scene that they saw. So this recitation should not be something that we do once a year during Gita Jayanti. We should make this part of our life. As Rupa Goswami says, we should make this recitation. It's a very important anga of bhakti. We should make this part of our life, whether it is one verse, half verse. If we can do a chapter every day, along with the chanting of the holy name, the Hare Krishna Maha Mantra, the different devotional aspects that we do, that Srila Prabhupada gave us, this is also part of it. We can incorporate that, whether you do it in the morning, afternoon, evening, it doesn't matter. Just make it part of our life, and we can see how this can benefit us, in this life, and as we progress our journey towards Krishna in the next life. So please take this. Beautiful day is not over yet. It's close to 4 hours. I'm pretty amazed that we were able to finish all this 18 chapter in almost less than 3 hours. It's amazing, because we had allocated almost 3.5 hours, but I'm so happy, and thanks to Madhumangal Prabhu so wonderfully coordinating it, and all the enthusiasm from the devotees. We had 18 families come together and recite each chapter. Thank you very much, and please keep this inspiration burning in our hearts. It will definitely enhance our devotional service to the Supreme Lord Bhagavan Sri Krishna. And what a wonderful day for us to remember and
think about, as I was mentioning in the beginning of the recitation, that Bhagavad Gita is the inspiration, or the essence behind it is action, action dedicated towards Krishna. So whatever we did for the last 3 hours, that action we dedicate at the lotus feet of the Supreme Lord Shri Krishna, that he may bless us with inspiration, determination, dedication to come more and more closer to him by the recitation of this beautiful verses that he spoke to his dear devotee Arjuna. Hare Krishna. Thank you very much. Thank you. Thank you so much, Balaram Prabhu. And thank you all the families that have participated. And I'm sorry if some of you could not participate in terms of recitation. But there are going to be multiple opportunities like this. Uh, with this inspiration, we definitely want to do more such things in the coming year 2021. So please stay tuned for that. When we have more details, we will inform you all. Before I end this session, just two quick announcements. One announcement is that those of you who are already part of some regular study group to not just recite the verses, which is nice, but to understand the meaning and deep dive into the study of Bhagavad Gita, there are multiple study groups that are being conducted by devotees like Balaram Prabhu, Paramatma Prabhu, and many others on this call, as well as those who are not on this call also. So please reach out to us, send us a text or an email or a message, and then we will definitely help you with locating a nearby study group. Nowadays, because of COVID, anyway, everything is online and remote. So you can be situated in your own place, but still join us all, join those groups, study groups to regularly, at least once a week, study Bhagavad Gita, or even more regularly also. So do let us know. And the second thing that I wanted to say is whatever I'm showing on this screen, the Gita uh, flyer, Live to Give campaign. It's going to run through January 7th. And we are celebrating today as the World Gita Day. And as part of this day, across the whole world, there is a commitment within ISKCON by the followers of Srila Prabhupada that we would like to distribute 2 million Bhagavad Gitas. And our temple has also said that, okay, we will also take part in this initiative. So we're trying to, we may not be able to do 2 million, we may not be able to do 1 million. We would like to one day, but whatever we want to do, we need your support. The best way you can support is take this message and give to others. And by giving, we mean literally giving Bhagavad Gita, or share the message, whatever you read. If you felt one verse that you felt inspired from today's reading, share it with others. Along with us, you can help us by distributing these books of Bhagavad Gita. You can take from us and distribute, or you can ask us to distribute on your behalf. Either way, you would get the Sukriti. So please help us to distribute these Gitas, as many as we want within the next 2 weeks, as many as you want. And our goal was to distribute 5,000 Bhagavad Gitas. And I would like to share with you all that by the grace of so many wonderful devotees, uh, of those of you who have supported, we have surpassed that goal by about 1,000 actually. I think by this day, Premasarvara Prabhu, you have the count, exact number, 6,400 number, something like that? I believe it's around 6,022 so far. 6,000, wonderful. So our goal was 5,000, thank you. So we have already surpassed, but that's not sufficient. We want to do more to, help the worldwide goal of 2 million. So together we can all come together to help this. So that's all I wanted to say. If you have questions about that initiative of Live to Give campaign, how to support the book distribution, Bhagavad Gita, especially in the next 2 weeks, like I said, it's going to end on January 7th. So you can take the books and gift to others, or ask us to distribute on your behalf. So with that, we will conclude for today. We would like to thank Srila Prabhupada for giving us this timeless wisdom. We would like to thank Srila Prabhupada for giving us this wisdom to us. And by thanking him, we will end this call. Srila Prabhupada ki
Jai. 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 Hey. Jai.